ॐ नमो नारायणाय। एवं चतुर्दश जगन्मयतां गतस्य पातालमीश तव पादतलं वदन्ति। पादोर्ध्वदेशमपि देवरसातलं ते गुल्फद्वयं खलु महातलमद्भुतात्मन्। जङ्घे तलातलमधोसुतलं च जानु किञ्चोरुभागयुगलं वितलातले द्वे। क्षोणीतलं जघनमम्बरमङ्गनाभिर्वक्षश्च शक्रनिलयस्तव चक्रपाणे। ग्रीवामहस्तव मुखं च जनस्तपस्तु भालं शिरस्तव समस्तमयस्य सत्यम्। एवं जगन्मयतनो जगदाश्रितैरपि अन्यैर्निबद्धवपुषे भगवन् नमस्ते। त्वद्ब्रह्मरन्ध्रपदमीश्वर विश्वकन्त छन्दांसि केशवघनास्तव केशपाशाः। उल्लासि चिल्लियुगलं द्रुहिणस्य गेहं पक्ष्माणि रात्रिदिवसौ सविता च नेत्रे। निःशेषविश्वरचना च कटाक्षमोक्ष कर्णौ दिशेष्वियुगलं तव नासिके द्वे। लोभत्रपे च भगवन्नधरोत्तरोष्ठौ तारागणाश्चरदनाशमनश्च दंष्ट्रा। मायाविलासहसितं श्वसितं समीरो जिह्वाजलं वचनमीशकुन्तपङ्क्ति। सिद्धादयस्वरगणामुखरन्ध्रमग्निर्देवाभुजास्तनयुगं तव धर्मदेवः। पृष्टं त्वधर्म इह देव मनः सुधांशु अव्यक्तमेव हृदयाम्बुजमम्बुजाक्ष। कुक्षिसमुद्रनिवहावसनं तु सन्धि शेभप्रजापतिरसौ वृषणौ च मित्र। श्रोणीस्थलं मृगगणापदयोर्नखास्ते हस्त्युष्ट्रसैन्धवमुखागमनं तु कालः। विप्रादिवर्णभवनं वदनाब्जबाहु चारूरुयुग्मचरणं करुणाम्बुधेति। संसारचक्रमयि चक्रधर क्रियास्ते वीर्यं महासुरगणोऽस्थिकुलादिशैलाः। नाड्यः सरित्समुदयस्तरवश्च रोम जीयादितं वपुरनिर्वचनीयमीश। ईदृग्जगन्मयवपुस्तव कर्मभाजा कर्मावसानसमये स्मरणीयमाहु। तस्यान्तरात्मवपुषे विमलात्मने ते वातालयाधिप नमोऽस्तु निरुन्धिरोगान्।